हरिः वो अस्य श्रीलक्ष्मी नृसिंह दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मी नृसिंहो देवता श्रीलक्ष्मी नृसिंह प्रीत्यध्ये जपे विनियोगः ध्यानम् सत्यज्ञानसुखस्वरूपममलम् क्षीराब्धिमध्यस्थितम् योगारूढमतिप्रसन्नवदनम् भूषा सहस्रोज्ज्वलम् त्रिलक्ष्यम् चक्रपिनाकसाभयकरान् बिभ्राणमर्कच्छविम् छत्रीभूतफणीन्द्रमिन्दुधवलम् लक्ष्मीनृसिंहम् भजे लक्ष्मीचारुकुतद्वन्द्वकुङ्कुमाङ्कितवक्षसे नमो नृसिंहनाथाय सर्वमङ्गलमूर्तये उपास्महे नृसिंहाख्यम् ब्रह्मवेदान्तगोचरम् भूयोल्लासितसंसारच्छेदहेतुम् जगद्गुरुम् ब्रह्म उवाच ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च वासुदेवाय वन्द्याय वरदाय वरात्मने वरदाभयहस्ताय वराय वररूपिणे वरेण्याय वरिष्ठाय श्रीवराय नमो नमः प्रह्लादवरदायैव प्रत्यक्षवरदाय च परात्पराय पाराय पवित्राय पिनाकिने पावनाय प्रसन्नाय पाशिने पापहारिणे पुरुष्टुताय पुण्याय पुरुहूताय ते नमः तत्पूरुषाय तथ्याय पुराणपुरुषाय च पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः पुष्पहासाय हासाय महाहासाय शाङ्गिने सिंहराजाय सिंहाय जगद्वन्द्याय ते नमः अट्टहासाय रोषाय ज्वालाहासाय ते नमः भूतावासाय वासाय श्रीनिवासाय खड्गिने खड्गजिह्वाय सिंहाय खड्गवासाय ते नमः नमो मूलाधिवासाय धर्मवासाय धर्मिणे धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च शुभञ्जयाय सूत्राय नमः शत्रुञ्जयाय च निरञ्जनाय नीराय निर्गुणाय गुणात्मने निष्प्रपञ्चाय निर्वाणप्रदाय निबिडाय च निरञ्जनाय नीराय निर्गुणाय गुणात्मने निरालम्बाय नीलाय निष्कलाय कलात्मने निमेषाय निबद्धाय निमेषगमनाय च निर्द्वन्द्वाय निराशाय निश्चयाय निजाय च निर्मलाय निदानाय निर्मोहाय निराकृते नमो नित्याय सत्याय सत्कर्मनिरताय च सत्यध्वजाय भुजाय मुञ्जकेशाय केशिने हरिकेशाय केशाय गुडाकेशाय वै नमः सुकेशायोर्ध्वकेशाय केशसंहारकाय च जलेशाय स्थलेशाय पद्मेशायोग्ररूपिणे पुष्पेशाय कुलेशाय केशवाय नमो नमः सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिणे दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रलोभिने प्रसन्नाय प्रबोधाय प्रभवे विभवे नमः प्रभञ्जनाय पान्थाय प्रमाय प्रतिमाय च प्रकाशाय प्रतापाय प्रज्वलायोज्ज्वलाय च ज्वालामालास्वरूपाय ज्वालाजिह्वाय ज्वालिने महाज्वालाय कालाय कालमूर्तिधराय च कालान्तकाय कल्पाय कलनाय कलाय च कालचक्राय चक्राय षट्चक्राय चक्रिणे अक्रूराय कृतान्ताय विक्रमाय क्रमाय च कृत्तिने कृत्तिवासाय कृतञ्जाय कृतात्मने संक्रमाय च क्रुद्धाय क्रान्तलोकत्रयाय च अरूपाय स्वरूपाय हरये परमात्मने अजेयायादिदेवाय ह्यक्षयाय क्षयाय च अघोराय सुघोराय घोरघोरतराय च नमस्तु घोरवीर्याय लसद्घोराय ते नमः
घोराध्यक्षाय दक्षाय दक्षिणार्हाय शम्भवे अमोघाय गुणौघाय ह्यनघायाघहारिणे मेघनादाय नादाय तुभ्यम् मेघात्मने नमः मेघवाहनरूपाय मेघश्यामाय मालिने व्यालयज्ञोपवीताय व्याघ्रदेहाय ते नमः व्याघ्रपादाय ते व्याघ्रकर्मणे व्यापकाय च विकटास्याय वीर्याय विष्टरस्रवसे नमः विकीर्णनखदंष्ट्राय नखदंष्ट्रायुधाय च विश्वक्सेनाय सेनाय विह्वलाय बलाय च विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे वीतशोकाय वित्ताय विस्तीर्णवदनाय च विधानाय विधेयाय विजयाय जयाय च विबुद्धाय विभावाय नमो विश्वम्भराय च वीतरागाय विप्राय विटृत्कनयनाय च विपुलाय विनीताय विश्वयोने नमो नमः विडम्बनाय वित्ताय विश्रुताय वियोनये विह्वलाय विवादाय नमो व्याहृतये नमः विरासाय विकल्पाय महाकल्पाय ते नमः बहुकल्पाय कल्पाय कल्पातीताय शिल्पिने कल्पनाय स्वरूपाय फणितल्पाय वै नमः चटित्प्रभाय तार्क्ष्याय तरुणाय तरस्विने रसनायान्तरिक्षाय तापत्रयहराय च तारकाय तमोघ्नाय तत्त्वाय च तपस्विने तक्षकाय तनुत्राय तडिते तरलाय च शतरूपाय शान्ताय शतधाराय ते नमः शतपत्राय ताक्षाय स्थितये शान्तमूर्तये शतक्रतुस्वरूपाय शाश्वताय शतात्मने नमः सहस्रशिरसे सहस्रवदनाय च सहस्राक्षाय देवाय दिशस्रोत्राय ते नमः नमः सहस्रजिह्वाय महाजिह्वाय ते नमः सहस्रनामधेयाय सहस्रजठराय च सहस्रबाहुवे तुभ्यम् सहस्रचरणाय च सहस्रार्कप्रकाशाय सहस्रायुधधारिणे नमो स्थूलाय सूक्ष्माय सुसूक्ष्माय नमो नमः सुक्षीणाय सुभिक्षाय शोराध्यक्षाय शूरिणे धर्माध्यक्षाय धर्माय लोकाध्यक्षाय वै नमः प्रजाध्यक्षाय शिक्षाय विपक्षक्षयमूर्तये कालाध्यक्षाय तीक्ष्णाय मूलाध्यक्षाय ते नमः अधोक्षजाय मित्राय सुमित्रवरुणाय च शत्रुघ्नाय ह्यविघ्नाय विघ्नकोटिहराय च रक्षोघ्नाय मधुघ्नाय भूतघ्नाय नमो नमः भूतपालाय भूताय भूतावासाय भूतिने भूतभेतालघाताय भूताधिपतये नमः भूतग्रहविनाशाय भूतसंयमिने नमः महाभूताय भृगवे सर्वभूतात्मने नमः सर्वारिष्टविनाशाय सर्वसम्पत्कराय च सर्वाधाराय सर्वाय सर्वार्तिहरये नमः सर्वदुःखप्रशान्ताय सर्वसौभाग्यदायिने सर्वज्ञानाद्यनन्ताय सर्वशक्तिधराय च सर्वेश्वर्यप्रदात्रे च सर्वकार्यविधायिने सर्वज्वरविनाशाय सर्वरोगापहारिणे सर्वाभिचारहन्त्रे च सर्वोत्पातविघातिने पिङ्गाक्षायैकशृङ्गाय द्विशृङ्गाय मरीचये बहुशृङ्गाय शृङ्गाय महाशृङ्गाय ते नमः माङ्गल्याय मनोज्ञाय मन्तव्याय महात्मने महादेवाय देवाय मातुलङ्गधराय च महामाय प्रसूताय मायिनेश्जलशायिने महोदराय मन्दाय मदनाय मदाय च मधुकैटभहन्त्रे च माधवाय मुरारये महावीर्याय धैर्याय चित्रवीर्याय ते नमः चित्रकर्माय चित्राय नमस्ते चित्रभानवे मायातीताय मायाय महावीराय ते नमः महातेजाय बीजाय तेजोधाम्ने च बीजिने तेजोमय नृसिंहाय तेजसाम्निधये नमः महादंष्ट्राय दंष्ट्राय नमः पुष्टिकराय च शिपिविष्टाय पुष्टाय तुष्टये परमेष्ठिने विशिष्टाय च शिष्टाय गरिष्ठायेष्ठदायिने नमो ज्येष्ठाय श्रेष्ठाय तुष्टायामित तेजसे अष्टाङ्गन्यस्तरूपाय सर्वदुष्टान्तकाय च वैकुण्ठाय विकुण्ठाय केशिकण्ठाय कण्ठिने कण्ठीरवाय लुण्ठाय निःशठाय हठाय च सत्त्वोद्रिक्ताय कृष्णाय रजोद्रिक्ताय वेधसे
तमोद्रिक्ताय रुद्राय ऋग्यजुस्साममूर्तये ऋतुध्वजाय कालाय मन्त्रराजाय मन्त्रिणे त्रिनेत्राय त्रिवर्गाय त्रिधाम्ने च त्रिशूलिने त्रिकालज्ञानरूपाय त्रिदेहाय त्रिधात्मने नमोऽस्त्रिमूर्तिवन्द्याय त्रितत्त्वज्ञानिने नमः अक्षोभ्याय निरुद्धाय ह्यप्रमेयाय भानवे अमृताय ह्यनन्दाय ह्यमितायामराय च अपमृत्युविनाशाय ह्यपस्मारविघातिने आनन्दायानरूपाय ह्यन्नायानभुजे नमः आद्याय निरवद्याय वेद्यायाद्भुतकर्मणे सद्योजाताय सन्ध्याय वैद्युताय नमो नमः विद्यातीताय शुद्धाय रागातीताय रागिणे योगीश्वराय योगाय गोहिताय गवाम्पते गन्धर्वाय गभीराय गर्जितायोर्जिताय च पर्जन्याय प्रवृद्धाय प्रधानपुरुषाय च पद्माभाय सुनाभाय पद्मनाभाय भासिने पद्मनेत्राय पद्माय पद्मायाः पतये नमः पद्मोदराय भूताय पद्मकल्पोद्भवाय च नमो हृत्पद्मवासाय भूपद्धोद्धरणाय च शब्दब्रह्मस्वरूपाय ब्रह्मरूपधराय च ब्रह्मणे ब्रह्मरूपाय ब्रह्मनेत्रे नमो नमः ब्रह्मादये ब्राह्मणाय ब्रह्मब्रह्मात्मने नमः सुब्रह्मण्याय देवाय ब्रह्मण्याय त्रिवेदिने परब्रह्मस्वरूपाय पञ्चब्रह्मात्मने नमः नमस्ते ब्रह्मशिरसे तथा स्वशिरसे नमः अधर्वशिरसे नित्यम् अशनिप्रतिमाय च नमस्ते तीक्ष्णदंष्ट्राय लोलाय ललिताय च लावण्याय ललित्राय नमस्ते लावकाय च लक्षणज्ञाय लक्ष्याय लक्षणाय नमो नमः रसद्वीपाय दीप्ताय विष्णवे प्रभविष्णवे दृष्टिमूलाय कृष्णाय श्रीमहाविष्णवे नमः पश्यामि त्वाम् महासिंहम् हारिणम् वनमालिनम् किरीटिनम् कुण्डलिनम् सर्वकम् सर्वतोमुखम् सर्वतः पाणिपादोरुम् सर्वतोक्षिशिरोमुखम् सर्वेश्वरम् सदातुष्टम् सत्त्वस्थम् समरप्रियम् बहुयोजनविस्तीर्णम् बहुयोजनमायतम् बहुयोजनहस्ताङ्घ्रिम् बहुयोजननासिकम् महारूपम् महावक्त्रम् महादंष्ट्रम् महाभुजम् महानादम् महारौद्रम् महाकायम् महाबलम् अनाभिर्ब्रह्मणो रूपमाकलाद्वैष्णवम् वपुः आशीर्षाद्रुद्रमीशानम् तदग्रे सर्वतः शिवम् नमोऽस्तु नारायण नारसिंह नमोऽस्तु नारायण वीरसिंह नमोऽस्तु नारायण क्रूरसिंह नमोऽस्तु नारायण दिव्यसिंह नमोऽस्तु नारायण व्याघ्रसिंह नमोऽस्तु नारायण पुच्छसिंह नमोऽस्तु नारायण पूर्णसिंह नमोऽस्तु नारायण रौद्रसिंह नमो नमो भीषणभद्रसिंह नमो नमो विज्वलनेत्रसिंह नमो नमो बृंहितभूतसिंह नमो नमो निर्मलचित्तसिंह नमो नमो निर्जितकालसिंह नमो नमः कल्पितकल्पसिंह नमो नमः कामदकामसिंह नमो नमस्ते भुवनैकसिंह भविष्णुस्त्वम् सहिष्णुस्त्वम् भ्राजिष्णुर्विष्णुरेव च पृथ्वी त्वमन्तरिक्षस्त्वम् पर्वतारण्यमेव च कलाकाष्ठादिदीप्तस्त्वम् मुहूर्तप्रहरादिकम् अहोरात्रम् त्रिसन्ध्यम् च पक्षमासत्तु वत्सरम् युगादिर्युगभेदस्त्वम् संयोगो युगसन्धयः नित्यम् नैमित्तिकम् काव्यम् महाप्रलयमेव च करणम् कारणम् कर्ता भर्ता हर्ता हरिस्वराट् सत्कर्ता सत्कृतिर्गोप्ता सच्चिदानन्दविग्रहः प्राणस्त्वम् प्राणिनाम् प्रत्यगात्मत्वम् सर्वदेहिनाम् सुज्योतिस्त्वम् परम् ज्योतिरात्मज्योतिः सनातनः ज्योतिर्लोकस्वरूपस्त्वम् ज्योतिर्ज्योतिषाम् दिभिः स्वाहाकारस्वधाकारो वशत्कारः कृपाकरः हन्ताकारो निराकारो वेदाकारश्च शङ्करः अकारादिक्षकारान्तः ओङ्कारो लोककारकः एकात्मात्वम् अनेकत्वम् चतुरात्मा चतुर्भुजः चतुर्मूर्तिः चतुर्दंष्ट्रश्चतुर्वेदमयोत्तमः लोकप्रियो लोकगुरुर्लोकेशो लोकनायकः लोकसाक्षी लोकपतिः लोकात्मा लोकलोचनः लोकाधारो बृहल्लोको लोकालोकमयो विभुः लोककर्ता महाकर्ता कृतकर्ता कृतागमः अनादिस्त्वम् अनन्तस्त्वम् अभूतो भूतविग्रहः स्तुतिस्तुत्यः स्तवप्रीतः स्तोता नेता नियामकः त्वम् गतिस्त्वम् मतिर्मह्यम् पिता माता गुरुः सखा
सुहृदश्चाप्तरूपस्त्वम् त्वाम् विना नात्र मे गतिः नमस्ते मन्त्ररूपाय ह्यस्त्ररूपाय ते नमः बहुरूपाय रूपाय पञ्चरूपधराय च भद्ररूपाय रूढाय योगरूपाय योगिनी समरूपाय योगाय योगपीठस्थिताय च योगगम्याय च सौम्याय ध्यानगम्याय ध्यायिनी ध्येयगम्याय धाम्ने च धामाधिपतये नमः धराधराय धर्माय धारणाभिरताय च नमो धात्रे विधात्रे च सन्धात्रे च धराय च दामोदराय दान्ताय दानवान्तकराय च नमः संसारवैद्याय भेषजाय नमोऽस्तु ते क्षीरध्वजाय क्षीराय वाताय प्रतिमाय च सारस्वताय संसारनाशनाय क्षमालिनी असिचर्मधरायैव षट्कर्मनिरताय च विकर्माय सुकर्माय परकर्मविघातिनी सुकर्मणे मन्मथाय नमो मर्माय मर्मिणे हरिचर्मवसानाय करालवदनाय च कवये पद्मगर्भाय भूगर्भाय कृपानिधे ब्रह्मगर्भाय गर्भाय बृहद्गर्भाय धूर्जटे नमोऽस्तु विश्वगर्भाय श्रीगर्भाय जितारये नमो हिरण्यगर्भाय हिरण्यकवचाय च हिरण्यवर्णदेहाय हिरण्याक्षविनाशिने हिरण्यकनिहन्त्रे च हिरण्यनयनाय च हिरण्यरेतसेतुभ्यम् हिरण्यवदनाय च नमो हिरण्यशृङ्गाय निःसृङ्गाय च शृङ्गिणे भैरवाय सुकेशाय भेषणायान्त्रमालिने चण्डाय तुण्डमालाय नमो दण्डधराय च श्रीखण्डतत्त्वरूपाय कमण्डलुधराय च नमस्ते दण्डसिंहाय सत्यसिंहाय ते नमः नमस्ते श्वेतसिंहाय पीतसिंहाय ते नमः नीलसिंहाय नीलाय रक्तसिंहाय ते नमः नमो हरिद्रसिंहाय धूम्रसिंहाय ते नमः मूलसिंहाय मूलाय बृहत्सिंहाय ते नमः पातालस्थितसिंहाय नमः पर्वतवासिने नमो जलस्थसिंहाय ह्यन्तरिक्षस्थिताय च कालाग्निरुद्रसिंहाय चण्डसिंहाय ते नमः अनन्तजिह्वसिंहाय अनन्तगतये नमः नमोऽस्तु वीरसिंहाय बहुसिंहस्वरूपिणे नमो विचित्रसिंहाय नारसिंहाय ते नमः अभयङ्करसिंहाय नरसिंहाय ते नमः सप्ताब्धिमेखलायैव सप्तसामस्वरूपिणे सप्तधातुस्वरूपाय सप्तच्छन्दोमयाय च सप्तलोकान्तरस्थाय सप्तस्वरमयाय च सप्तार्चीरूपदमुष्ट्राय सप्ताश्वरधरूपिणे स्वच्छाय स्वच्छरूपाय स्वच्छन्दाय नमो नमः श्रीवत्साय सुवेशाय श्रुतये श्रुतमूर्तये शुचिस्रवाय शूराय सुभोगाय सुधन्विने शुभ्राय सुरनाथाय सुलभाय शुभाय च सुदर्शनाय सूक्ताय निरुक्ताय नमो नमः सुप्रभावस्वभावाय भवाय विभवाय च सुशाखाय विशाखाय सुमुखाय सुखाय च सुनखाय सुदंष्ट्राय सुरथाय सुधाय च नमः खड्वाङ्गहस्ताय खेटमुद्गरपाणये साङ्ख्याय सुरमुख्याय प्रख्यातप्रभवाय च खगेन्द्राय मृगेन्द्राय नगेन्द्राय ध्रुवाय च नागकेयूरहाराय नागेन्द्रायाघमर्दिने नदीवासाय नागाय नानारूपधराय च नागेश्वराय नग्नाय नमितायामिताय च नागान्तकरधायैव नरनारायणाय च नमो मत्स्यस्वरूपाय कच्छपाय नमो नमः नमो यज्ञवराहाय श्रीनृसिंहाय ते नमः विक्रमाक्रान्तलोकाय वामनाय महूजसे नमो भार्गवरामाय रावणान्तकराय च नमस्ते बलरामाय कंसप्रध्वंसकारिणे बुद्धाय बुद्धरूपाय तीक्ष्णरूपाय कल्किने आत्रेयायाग्निनेत्राय कपिलाय द्विजाय च क्षेत्राय पशुपालाय पशुभक्त्राय ते नमः गृहस्थाय वनस्थाय यतये ब्रह्मचारिणे स्वर्गापवर्गदात्रे च तद्भोक्त्रे च मुमुक्षवे सालग्रामनिवासाय क्षीराब्धिनिलयाय च श्रीशैलाद्रिनिवासाय शैलवासाय ते नमः योगिहृत्पद्मवासाय महाहंसाय ते नमः गुहावासाय गुह्याय गुप्ताय गुरवे नमः नमो मूलाधिवासाय नीलवस्त्रधराय च पीतवस्त्रधरायैव रक्तवस्त्रधराय च रक्तमालाविभूषाय रक्तगन्धानुलेपिने धुरन्धराय धूर्ताय दुर्गमाय धुराय च दुर्मताय दुरन्ताय दुर्धराय नमो नमः दुर्निरीक्षाय दीप्ताय दुर्धर्माय द्रुमाय च दुर्भेदाय दुराशाय दुर्लभाय नमो नमः
दृप्ताय दीप्तवक्त्राय उद्वृत्राय नमो नमः उन्मत्ताय प्रमत्ताय नमो दैत्यारये नमः रसज्ञाय रसेशाय ह्यकर्णनयनाय च वन्ध्याय परिवेशाय रज्जाय रसिकाय च ऊर्ध्वोष्मायोर्ध्वदेहाय नमस्ते चोर्ध्वरेतसे पद्मप्रध्वंसिकान्ताय शङ्खचक्रधराय च गदापद्मधरायैव पञ्चबाणधराय च कामेश्वराय कामाय कामरूपाय कामिने नमः कामविहाराय कामरूपधराय च सोमसूर्याग्निनेत्राय सोमपाय नमो नमः नमः सोमाय वामाय वामदेवाय ते नमः सामस्वराय सौम्याय भक्तिगम्याय ते नमः कूष्माण्डनाथाय सर्वश्रेयस्कराय च भीष्माय भीकरायैव भीमविक्रमणाय च मृगग्रीवाय जीवाय जिताय जितकाशिने जटिने जामदज्ञाय नमस्ते जातवेदसे जपाकुसुमवर्णाय जप्याय जपिताय च जरायुजायाण्डजायसेत् अजायोद्भिदाय च जनार्दनाय रामाय जाह्नवीजनकाय च जराजन्मविदूराय प्रद्युम्नाय प्रबोधिने रौद्रजिह्वाय रुद्राय वीरभद्राय ते नमः चिद्रूपाय समुद्राय कद्रुद्राय प्रचेतसे इन्द्रियायेन्द्रियज्ञाय नम इन्द्रानुजाय च अतीन्द्राय सान्द्राय हीन्दिरापतये नमः ईशानाय च हीड्याय हीप्सिताय त्विनाय च व्योमात्मने च व्योम्ने च नमस्ते व्योमकेशिने व्योमोद्धराय च व्योमवक्त्राय सुरघातिने नमस्ते व्योमदंष्ट्राय व्योमवासाय ते नमः सुकुमाराय माराय सिंसुमाराय ते नमः विश्वाय विश्वरूपाय नमो विश्वात्मकाय च ज्ञानात्मकाय ज्ञानाय विश्वेशाय नरात्मने एकात्मने नमस्तुभ्यम् नमस्ते द्वादशात्मने चतुर्विंशतिरूपाय पञ्चविंशतिमूर्तये षड्विंशतिकात्मने नित्यम् सप्तविंशतिकात्मने धर्मार्थकाममोक्षाय विमुक्ताय नमो नमः भावशुद्धाय साध्याय सिद्धाय शरभाय च प्रबोधाय सुबोधाय नमो बुद्धिप्रदाय च स्निग्धाय च विदग्धाय मुग्धाय मुसये नमः प्रियश्रवाय श्राव्याय सुश्रवाय श्रवाय च ग्रहेशाय महेशाय ब्रह्मेशाय नमो नमः श्रीधराय सुतीर्थाय हयग्रीवाय ते नमः उग्राय चोग्रवेगाय उग्रकर्मरताय च उग्रनेत्राय व्यग्राय समग्रगुणशालिने बालग्रहविनाशाय पिशाचग्रहघातिने दुष्टग्रहनिहन्त्रे च निग्रहानुग्रहाय च वृषध्वजाय वृष्ण्याय वृषभाय वृषाय च उग्रस्रवाय शान्ताय नमः श्रुतिधराय च नमस्ते देवदेवेश नमस्ते मधुसूदन नमस्ते पुण्डरीकाक्ष नमस्ते दुरितक्षय नमस्ते करुणासिन्धो नमस्ते समितिञ्जय नमस्ते नारसिंहाय नमस्ते गरुडध्वज यज्ञध्वज नमस्तेऽस्तु कालध्वज जयध्वज अग्निनेत्र नमस्तेऽस्तु नमस्ते ह्यमरप्रिय सिंहनेत्र नमस्तेऽस्तु नमस्ते भक्तवत्सल धर्मनेत्र नमस्तेऽस्तु नमस्ते करुणाकर पुण्यनेत्र नमस्तेऽस्तु नमस्ते भीष्टदायक नमो नमस्ते जयसिंहरूप नमो नमस्ते नरसिंहरूप नमो नमस्ते गुरुसिंहरूप नमो नमस्ते रणसिंहरूप नमो नमस्ते गुरुसिंहरूप नमो नमस्ते लघुसिंहरूप ब्रह्म उवाच उद्वृत्तम् गर्वितम् दैत्यम् निहत्याजोऽसुरद्विषम् देवकार्यम् महत्कृत्वा गर्जसे स्वात्मतेजसा अतिरौद्रमिदम् रूपम् दुःसहम् दुरतिक्रमम् दृष्ट्वैता देवताः सर्वा शङ्कितास्त्वामुपागताः एतान् पश्य महेशानम् ब्रह्माणम् मां शचीपतिम् दिक्पालाद्वादशादित्यान् रुद्रान् उरगराक्षसान् सर्वान् ऋषिगणान् सप्तमातृर्गौरीम् सरस्वतीम् लक्ष्मीम् नदीश्च तीर्थानि रतिम् भूतगतानपि प्रसीदत्वम् महासिंहः ह्युग्रभावमिमुम् त्यज प्रकृतिस्थो भवत्वम् हि शान्तभावम् च धारय इत्युक्त्वा दण्डवद्भूमौ पपात स पितामहः प्रसीदत्वम् प्रसीदत्वम् प्रसीदेति पुनः पुनः मार्कण्डेय उवाच दृष्ट्वा तु देवताः सर्वाः श्रुत्वा ताम् ब्रह्मणो गिरम्
स्तोत्रेणानेन सन्तुष्टः सौम्यभावमधारयत् अब्रवीन्नारसिंहस्तान् वीक्ष्य सर्वान् सुरोत्तमान् भो भो देवगणाः सर्वे पितामहपुरोगमाः शृणुध्वम् मनुवाक्यम् च भवन्तु विगतज्वराः यद्धितम् भवताम् मानम् तत्करिष्यामि साम्प्रतम् सुरानाम सहस्रम् मे त्रिसन्ध्यम् यः पठेत् शुचिः शृणोति श्रावयति वा पूजान्ते भक्तिसंयुतः सर्वान् कामानवाप्नोति जीवेत् शरदाम् शतम् यो नामभिर्नृसिंहाद्यैः अर्चयेत् क्रमशो मम सर्वतीर्थेषु यत्पुण्यम् सर्वयज्ञेषु यत्फलम् सर्वपूजासु यत्प्रोक्तम् तत्सर्वम् लभते नरः जातिस्मरत्वम् लभते ब्रह्मज्ञानम् सनातनम् सर्वपापविनिर्मुक्तः तद्विष्णोः परमम् पदम् यो नाम कवचम् बद्ध्वा विचरेद्विगतज्वरः भूतभेतालकूष्माण्डपिशाच ब्रह्मराक्षसाः शाकिनी ढाकिनी ज्येष्ठासिनी बालग्रहादयः दुष्टग्रहास्त नश्यन्ति यक्षराक्षसपन्नगाः ये च सन्ध्याग्रहाः सर्वे चण्डालग्रहसंज्ञिकाः निशाचरग्रहाः सर्वे प्रणश्यन्ति च दूरतः कुक्षिरोगश्च हृद्रोगः शूलापस्मार एव च एकाहिकम् द्व्याहिकम् च चातुर्धिकमहाज्वरम् अथ यो व्याधयश्चैव रोगाधिदेवताः शीघ्रम् नश्यन्ति ते सर्वे नृसिंहस्मरणाकुलाः राजानोदासताम् यान्ति शत्रवो यान्ति मित्रताम् जरानिस्खलताम् यान्ति वह्नयो यान्ति शीतताम् विषाञ्जमृतताम् यान्ति नृसिंहस्मरणात्सुराः राज्यकामो लभेद्राज्यम् धनकामो लभेद्धनम् विद्याकामो लभेद्विद्याम् बद्धो मुच्येत बन्धनात् व्यालव्याघ्रभयम् नास्ति चोरसर्पादिकम् तथा अनुकूलाद् भवेद्भार्या लोकैश्च परिपूज्यते सुपुत्रान् धनधान्यम् च पशूंश्च विविधानपि एतत् सर्वमवाप्नोति नृसिंहस्य प्रसादतः जलसन्दरणे चैव पर्वतारोहणे तथा वनेऽपि विचरन्मर्त्यो व्याघ्रादिविषमे पथि बिलप्रवेशे पाताले नारसिंहमनुस्मरेत् ब्रह्मघ्नश्च पशुघ्नश्च भ्रोणः गुरुतल्पकः मुच्यते सर्वपापेभ्यः कृतघ्नः स्त्रीविघातकः वेदानाम् दूषकश्चापि मातापितृविनिन्दकः असत्यस्तु सा यज्ञनिन्दको लोकनिन्दकः स्मृत्वा सकृन्नृसिंहम् तु मुच्यते सर्वकिल्बिषैः बहुनात्र किमुक्तेन स्मृत्वा तम् शुद्धमानसः यत्र यत्र चरेन्मर्त्यः नृसिंहस्तत्र गच्छति गच्छम् तिष्ठस्वपन्मर्त्यः जाग्रच्चापि ग्रसन्नपि नृसिंहेति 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 सदा स्मर पुमान्न लिप्यते पापैर्भुक्तिम् मुक्तिम् च विन्दति नारी सुभगता वेति सौभाग्यम् च सुरूपताम् भर्तुः प्रियत्वम् लभते न वैधव्यम् च विन्दति न सपत्नीम् च जन्मान्ते सम्यग्ज्ञानी द्विजो भवेत् भूमिप्रदक्षिणान्वर्त्यो यत्फलम् लभते चिरात् तत्फलम् लभते नारसिंहमूर्तिप्रदक्षिणात् मार्कण्डेय उवाच इत्युक्त्वा देवदेवेशो लक्ष्मीमालिङ्ग्यलीलया प्रह्लादस्याभिषेकस्तु ब्रह्मणे चोपदिष्टवान् श्रीशैलस्य प्रदेशे तु लोकानाम् हितकाम्यय स्वरूपम् स्थापयामास प्रकृतिस्थो भवत्तदा ब्रह्मापि दैत्यराजानम् प्रह्लादमभिषिच्य च दैवतैः सह सुप्रीतो ह्यात्मलोकम् ययौ स्वयम् हिरण्यकशिपोर्भीत्या प्रपलाय शचीपतिः स्वर्गराज्यात् परिभ्रष्टो युगानामेकसप्ततिः नृसिंहेन हते दैत्ये तदा स्वर्गमवापसः दिक्पालकाश्च सम्प्राप्ताः स्वम् स्वस्थानमनुत्तमम् धर्मे मतिसमस्तानाम् जनानामभवत्तदा एतन्नाम सहस्रस्तु ब्रह्मणा निर्मितम् पुरा पुत्रान् सनकादीन् महामुनीन् ऊचुस्ते तद्गतः सर्वे लोकानाम् हितकाम्यय देवता ऋषयः सिद्धाः यक्षविद्याधरोरगाः गन्धर्वास्तमनुष्याश्च इहामुत्रफलैषिणः अस्य स्तोत्रस्य पठनात् विशुद्धमनसो भवन्
सनत्कुमारात् सम्प्राप्तो भरद्वाजो मुनिस्तदा तस्मादाङ्गीरसः प्राप्तस्तस्मात् प्राप्तो महामतिः जग्राह भार्गवस्तस्मादग्निमित्राय सोऽब्रवीत् जैगीषव्याय सप्राह ऋतुकर्णाय संयमी विष्णुमित्राय सप्राह सोऽब्रवीत् वनाय च तस्मादवापशाण्डिल्यो गर्गाय प्राह वै मुनिः ऋतुञ्जयाय सप्राह सोऽपि बोधायनाय च क्रमात् स विष्णवे प्राह सप्राहोद्दामकुक्षये सिंहतेजास्तु तस्माच्च शिवप्रियाय ददौ उपदिष्टोऽस्म्यहम् तस्मादिदम् नाम सहस्रकम् तत्प्रसादादमृत्युर्मे यस्मात् कस्माद्भयम् न च मया च कथितम् नारसिंहस्तोत्रमिदम् तव त्वम् हि नित्यम् शुचिर्भूत्वा तमाराधय शाश्वतम् सर्वभूताश्रयम् देवम् नृसिंहम् भक्तवत्सलम् पूजयित्वा स्तवम् जप्त्वा हुत्वा निश्चलमानसः प्राप्नुषे महतीम् सिद्धिम् सर्वान् कामान् नरोत्तम अयमेव परो धर्मस्त्विदमेव परम् तपः इदमेव परम् ज्ञानम् यदमेव महद्व्रतम् अयमेव सदाचारो ह्ययमेव महामखः इदमेव त्रयो वेदा शास्त्राण्यागमनानि च नृसिंहमन्त्रात् अन्यत्र वैदिकस्तु न विद्यते यदि हास्ति तदन्यत्र यन्नेहास्ति न तत्क्वचित् कथितम् नारसिंहस्य चरितम् पापनाशनम् सर्वमन्त्रमयम् तापत्रयोपशमनम् परम् सर्वार्थसाधनम् दिव्यम् किम् भूय श्रोतुमिच्छसि ॐ नम इति श्रीनृसिंहपुराणे स्तोत्ररत्नाकरे श्रीनरसिंहप्रादुर्भावे आपदुद्धारघोरवीरलक्ष्मीनृसिंह दिव्यसहस्रनाम स्तोत्रमन्त्रराजः सर्वार्थसाधनम् नाम 200तमोऽध्यायः समाप्तः।